श्री गुरुचरणं संकटहर गणेश स्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तवाजं स्मरेणत्यं आयु कामात सिद्धये प्रणमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवं बालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि तृतीयं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धि